अथ श्री सूक्त ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां व्रतमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपवै श्रीमारदेवी जुषतां कांसौस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फला नितपसानुदन्तु मायान्तराह्याश्च बाह्या अलक्ष्मीः उपेतु मां देवसखः प्रीतिश्च सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे चुप्तिपासां मलां ज्येष्ठां न लक्ष्मीं नश्ययाम्यहम् अभूति समृद्धिं च सर्वान् निर्णुत मे गृहा गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः करदमेन प्रजाभूतां मयि सम्भव करदम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु शीघ्राणि चिक्ली तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्यादाजमन्वहम् सूक्तं पञ्चदशचर्च श्रीकामः सततं जपे पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामस्य देहि मे पद्मानने पद्मविपत्र पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पुत्रपौत्रधनं धान्यं हस्तास्वादिगवे रतं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्
वरुणो धनमस्तु मे वैनतेय सोमं पिबतु पित्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मत्सर्या न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सरसजनीलये सरोजहस्ते धवलतरा सुखगन्धमाल्यशोभि भगवति हरिवल्लभी मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामच्युतवल्लभाम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवरचस्यमायुष्यमारोग्यमा विदाक्षोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ